అందరికీ నమస్కారం. శ్రీ విష్ణు సహస్రనామ స్తోత్రం ధ్యానం. క్షీరోదన్వత్ప్రదేశే శుచిమని విలసైకతే మౌక్తికానాం మాలాక్లుప్తా సమస్తస్ఫటికమణినిభైర్మూర్తికైర్మండితాంగః శుభ్రైరభ్రైరదర్భైరుపరివిర్షితైర్ముక్తపీయూषवर्षैः आनन्दीना पुनीयादरिनल्लगदाशङ्खपाणिर्मुकुन्दः भूपादो यस्य नाभिर्वेदसुनिलश्चन्द्रसूर्यौ च नेत्रे कर्णावासा शिरोध्योर्मुखमपि दहनो यस्य वास्तेयमब्धिः अन्तस्तं यस्य विश्वं सुरनरखगो भोगिगन्धर्वदैत्यैः चित्रं रम्यते तं त्रिभुवनवपुषं विष्णुमेषं नमामि. ओं नमो भगवते वासुदेवाय. शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौसेयवासं श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं. नमः समस्तभूतानाम् आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम्. छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमं बुधस्याममायताक्षमलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये. ॐ नमो नारायणाय.